नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभाग पक्षतः अंतर्जाल माध्यमेन ब्रह्मसूत्र शांकर भाष्यस्य चतुर्थाध्यायम् आश्रित्य व्याख्यानमाला आयोजिता वर्तते। अस्याः संस्कृत दर्शन विभाग पक्षतः व्याख्यानमालायाः आयोजने हेतुभूतेभ्यः अस्माकं विश्वविद्यालयस्य प्रतिकुलाधिपतिपादेभ्यः महाराजपादेभ्यः आत्मप्रियानंद स्वामीपादेभ्यः प्रणामपूर्वकं वयं धन्यवादान् अर्पयामः। अत्र च कार्यशालायाः अस्याः समारंभं कर्तुं वयं प्रवर्तामहे। तत्रादौ अस्माकं छात्रेभ्यः प्रियेभ्यः वयं प्रार्थयामहे यत् अत्र समागत्य सर्वेपि छात्राः मंगलपद्यगानार्थं चिताः आगत्य मंगलपद्यं गीत्वा कार्यक्रमस्यास्य शोभां वर्धयन्तु इति च पुनः पुनः प्रार्थयामहे। श्रीगुरुभ्यो नमः। हरिः ओम्। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानामालयं करुणालयं
नमामि भगवत्पादशङ्करं लोकशङ्करम्। प्रियेभ्यः छात्रेभ्यः मंगलपद्यं गीतवद्भ्यः पौनःपुन्येन धन्यवादाः। अधुना ब्रह्मसूत्र शाङ्करभाष्यस्य चतुर्थाध्यायं विषयीकृत्य व्याख्यानार्थं समागताः सन्ति अस्माकं प्रियाः मान्याः वेदान्तशास्त्रनिपुणाः श्री एन कुवलयदत्त महाभागाः। तेषाम् अस्यां सभायां स्वागतमस्ति। इमे आचार्याः सामवेदपण्डिताः क्रमान्तं सामवेदाध्ययनं कृतवन्तः। अद्वैतवेदान्तशास्त्रे च तेनाली परीक्षाम् उत्तीर्य स्थिताः। श्री गणपति सच्चिदानंद वेद पाठशालायाम् अवधूत दत्तपीठे मैसूरनगरे कार्यरताः अस्मासु अत्र उपस्थिताः सन्ति। एतेषां महाभागानां श्री एन कुवलयदत्तवर्याणाम् अन्तर्जालमाध्यमेन व्याख्यानमालायाः अस्याः व्याख्यातृरूपेण प्राप्तिः जाता इति महतः प्रमोदस्य विषयः। एतेभ्यः पुनः पुनः धन्यवादाः वितीर्यन्ते। एतेषाञ्च स्वागतमस्माभिः विधीयते। अत्रैव च महोदयः स्वयं ब्रह्मसूत्र शाङ्करभाष्यस्य चतुर्थाध्याय विषये व्याख्यानं विधास्यति एव, अथापि अहं किञ्चित् वच्मि। वेदान्तवाक्यकुसुमग्रथनार्थत्वात् सूत्राणाम् इति शङ्करभगवत्पादैः ब्रह्मसूत्राणां प्रयोजनं स्वभाष्ये एव उक्तमस्ति। वेदान्तवाक्यानि हि सूत्रैः उदाहृत्य विचार्यन्ते इति भगवत्पादाः आहुः। मुण्डकोपनिषद्भाष्ये च संक्षेपविस्तराभ्याम् उक्तः अर्थः बुद्धिगम्यः भवति इति वदद्भिः भाष्यकारैः यथा सूत्रं तद्भाष्यं च इत्येव उदाहरणमपि प्रदत्तमस्ति। अतः स्पष्टं ज्ञायते सूत्राणि संक्षेपतः अर्थं गमयन्ति, तस्यैव अर्थस्य विस्तरः भाष्ये लभ्यते। सूत्राणाम् अर्थावगमे शाङ्करं भाष्यमेव प्रमाणभूतम् इति वयं चिन्तयामः। तत्र च भाष्यस्य माहात्म्यं सर्वैः ज्ञायते, सूत्राणां च विभागः अपि ज्ञायते। अथापि उच्यते यत् समन्वय अविरोध साधन फलाध्याय रूपेण चतुर्षु अध्यायेषु सूत्राणि विभक्तानि सन्ति। ब्रह्मसूत्र विभागः वर्तते। भगवत्पादानां भाष्यं च प्रसन्नं गंभीरं वर्तते इति प्राचाम् आघोषः। अतः ईदृशम् उत्कृष्टं वस्तु उपलभ्य अस्माभिः अवश्यम् अनुसन्धेयमेव। यदि हस्ते रत्नं लभ्यते तर्हि तत् न त्याज्यं न क्षेपणीयम् अपि तु धारणीयं। तद्वत् अस्माभिरपि इदानीं रत्नं प्राप्तमस्ति, तस्य भाष्यरूपस्य रत्नस्य रक्षणं कर्तव्यमस्ति, तद् धारणीयमस्ति। अतः वेदान्तानाम् अर्थनिरूपणपरं यत् शाङ्करं भाष्यं तत्र अपि चतुर्थाध्यायः फलाध्यायः
भाष्यकृद्भिः अत्यन्तं रोचकया शैल्या व्याख्यातः। तस्य अनुसन्धानार्थं वयं सिद्धाः स्मः। अहम् एतावदेव भाष्यविषये सूत्रग्रन्थविषये च उक्त्वा विरमामि। पुनः पुनः श्रीमतां श्री एन् कुवलयदत्त महाभागानाम् अस्मासु स्वागतमस्ति। तेषां पुनः पुनः अस्मत्पक्षतः, विभागपक्षतः, विश्वविद्यालयपक्षतः स्वागतं व्याहरामः। अद्य 26 दिनाङ्कादारभ्य मार्च मासस्य 2 दिनाङ्कं 27 दिनाङ्कं यावद्वा या इयं सभा प्रवर्तिष्यते, व्याख्यानमाला प्रवर्तिष्यते, तस्यां व्याख्यानमालायां सर्वेषामपि छात्राणामपि श्रोतॄणामपि स्वागतमस्ति। सर्वेपि अत्र भागग्राहिणः अहमहमिकतया भागं गृहीत्वा व्याख्यानमाला निमित्तं ये नियमाः अत्र अस्माभिः प्रदर्श्यन्ते, प्रदीयन्ते, तेषां नियमानां यथावत् परिपालनं कुर्वन्तः भवन्तः सर्वेपि अत्र भागं गृह्णन्तु इति च सम्प्रार्थये। पुनरपि श्री एन् कुवलयदत्त महोदयाः अत्र सम्प्रार्थ्यन्ते इतः परं तेषां व्याख्यानमालायाः अव्याहतरूपेण अत्यन्तं दक्षतया ते चालयन्तु, व्याख्यानानि च कुर्वन्तु इति च सम्प्रार्थ्यन्ते। पुनः पुनः धन्यवादः, नमस्कारश्च, नमो नमः। मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुर्लोकोत्तरकीर्तिरेव कामाक्षि। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रूयते खलु सम्यक्? आचार्य भवतु। इदानीं चतुर्थाध्यायस्य प्रथमपादः आरभ्यते। प्रथमतः अध्यायार्थाः के सन्ति इति किञ्चित् विचारयामः। प्रथमाध्यायस्य समन्वयः अर्थः। तत्र वेदान्तानाम् अद्वितीये ब्रह्मणि समन्वयः कृतः। तदनन्तरं द्वितीयपादे अविरोधः प्रतिपादितः। नाम तन्त्रान्तरैः यः विरोधः उद्भावितः तेषां परिहारः, एवं स्वपक्षे परस्परविरोधः नाम वेदान्तानां परस्परविरोधम् उद्भाव्य तस्यापि परिहारः तत्र प्रतिपादितः। तदनन्तरं तृतीये पादे साधनविषयः विचारः। ब्रह्मज्ञान साधनेषु विचारः, एवं उपासना विषये च विचारः तत्र कृतः। नाम अपरब्रह्मलोक प्राप्ति साधनानि यानि उपासनानि तेषां विषयेपि विचारः तत्र बहु कृतः। इदानीं फलविषये विचारः प्रतिपादनीयः। मोक्षरूपफलं वा अथवा सगुणब्रह्मलोकप्राप्तिरूपफलं वा अत्र प्रतिपादनीयं वस्तुतः। किन्तु प्रथमतः किञ्चिदिव तृतीयाध्यायस्य शेषः अत्र प्रवर्तते। नाम साधनविषयकः एव विचारः किञ्चिदिव नाम केषुचित् अधिकरणेषु स एव विचारः प्रवर्तते। इदानीं तदेव अत्र भाष्यतः पश्यामः। इदानीम् एकैकां पङ्क्तिं पठित्वा तस्य समन्वयं सम्पादयिष्यामि, तथा शृणोतु। भवतु। प्रथमतः अत्र आवृत्त्यधिकरणम्। आवृत्तिरसकृदुपदेशात् इति प्रथमं सूत्रम्। भवतु। अत्र संक्षेपतः किञ्चित् विषय पूर्वपक्षसिद्धान्तौ सिद्धान्ताः उच्यन्ते। अत्र विषयस्तावत् श्रवणं मननं निदिध्यासनम् इति त्रयम् अत्र विषयः।
इदं च ब्रह्मज्ञानसाधनमेव खलु, साधनविषये एव विचारः इत्युक्तः। एवञ्च ब्रह्मज्ञानसाधनीभूतं यत् श्रवणमनननिदिध्यासात्मकं वर्तते तत्त्रितयं सकृदनुष्ठेयं वा अथवा आवृत्त्या अनुष्ठेयं वा इति अत्र विचारः क्रियते। नाम एकवारं श्रवणं वेदान्तश्रवणम् एकवारं क्रियते चेत् अलम्, एवं मननं तथा निदिध्यासनमपि एकैकवारं क्रियते चेत् अलं वा अथवा आवृत्त्या कर्तव्यं वा इति तत्र संशयः, विचारः तत्र प्रवर्तते। पूर्वपक्षस्तावत् सकृदेव एकवारं क्रियते चेत् अलम् इति पूर्वपक्षिणः वदन्ति। तत्र सिद्धान्तस्तु आवृत्त्या कर्तव्यम् इति। तदेव किञ्चित् विचारयामः। तृतीये अध्याये परापरासु विद्यासु साधनाश्रयः विचारः प्रायेण अत्यगात्। तृतीये अध्याये साधनाश्रयः विचारः प्रायेण समाप्तः। अथेह चतुर्थे फलाश्रयः आगमिष्यति। चतुर्थे फलाश्रयः विचारः कर्तव्यः, अग्रे आगमिष्यति। प्रसङ्गागतञ्च अन्यदपि किञ्चित् चिन्त्यते। मध्ये नाम केवलं फलाश्रयः एव विचारः नास्ति, अपि तु फलाश्रयविचारेषु प्रसङ्गागतम् अन्यदपि। इदानीं ब्रह्मज्ञानार्थं गतिः नापेक्षते। ब्रह्मज्ञानानन्तरं मुक्तौ गतिः नापेक्षते, अत्रैव समवनीयन्ते इति श्रुतयः सन्ति। किन्तु सगुणब्रह्मलोकप्राप्तिस्तु अपेक्षते एव, गतिः तत्र अपेक्षते। उपासनया सगुणब्रह्मलोकप्राप्तिः यत्र वक्तव्या तत्र तु गतिपूर्विका एव प्राप्तिः वक्तव्या। एवञ्च तादृशगतिविचारः, मार्गविचारः इत्यादिकं सर्वमपि प्रसङ्गागतम् अत्र विचार्यते चतुर्थे अध्याये। भवतु प्रथमं तावत् कतिभिश्च अधिकरणैः साधनाश्रयविचारशेषमेव अनुसरामः। केषुचित् अधिकरणेषु साधनाश्रयः एव विचारः अत्र क्रियते। भवतु आत्मावारे द्रष्टव्य श्रोतव्यो मन्तव्यो निदिध्यासितव्यः। अस्य अर्थं जानन्त्येव। अरे अरे शिष्य अथवा अरे इति सम्बोधनम्। अरे आत्मा द्रष्टव्यः, आत्मदर्शनं कर्तव्यम् इति। तत्र यद्यपि द्रष्टव्यः इति विधिवत् श्रूयते, किन्तु अत्र विधिर्नैव सम्भवति। केनापि पक्षे कस्यचिदपि पक्षे अत्र विधिर्न सम्भवति। तत्र सिद्धान्तलेशसङ्ग्रहे श्रुतमिति भाति। एतेषां विवरणाचार्याणां मते श्रवणादिषु विधिर्वर्तते, भामतीकाराणां पक्षे श्रवणादिषु विधिर्नास्ति इति तत्र श्रुतं खलु। किन्तु ब्रह्मज्ञानविषये तु कस्यचिदपि मते विधिर्नैव वर्तते। तत्र आदौ आचार्यैरेव स्वयम् उक्तं चतुर्थे सूत्रे द्रष्टव्यः इत्यत्र विधिः नैव सम्भवति। कुतः न सम्भवति? ज्ञानं सम्पादय इति या उक्तिर्वर्तते सा उक्तिः कुण्ठी भवति, उपलादिप्रयुक्तक्षुरतैक्ष्ण्यवत् कुण्ठी भवति इति तत्र उक्तं खलु। नाम तत् पश्य, घटं पश्य इत्युक्तौ घटदर्शनार्थं चक्षुरादि व्यापारं कुरु इति व्यापारे एव विधिः तत्र पर्यवस्यति, न तु दर्शने विधिः। ज्ञाने विधिः कर्तुं नैव शक्यते, यतः ज्ञानं वस्तुतन्त्रं भवति, न तु पुरुषव्यापारतन्त्रम्। तर्हि अस्माकं हस्ते किं भवति? चक्षुरादिव्यापार करणार्थम् अस्माकं शक्तिर्भवति। नाम इदानीं तत्र घटः भविष्यति, चक्षुः उद्घाट्य यदि पश्यामः तर्हि घटः दृश्यते। यदि घटः तत्र नास्ति तर्हि शतवारं दृष्टं चेदपि घटः नैव दृश्यते। कुतः? वस्तुतन्त्रं ज्ञानं। सम्यक्। एवञ्च आत्मावारे द्रष्टव्यः इत्यत्र दर्शनं नैव विधीयते। तर्हि किं विधीयते? श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति श्रवणं मननं निदिध्यासनं च एतत्त्रयं विधीयते। भवतु तदनन्तरं तमेव धीरो विज्ञाय प्रज्ञां कुर्वीत ब्राह्मणः इति। अत्रापि पूर्ववाक्ये आत्मदर्शनम् अनूद्य आत्मदर्शनार्थं श्रवणं मननं निदिध्यासनं कर्तव्यम् इत्युक्तं खलु। एवमेव अत्र किमुच्यते? तमेव धीरो विज्ञाय प्रज्ञां कुर्वीत। अत्र प्रज्ञां कुर्वीत इत्युक्तौ अनुभवः सम्पादनीयः, नाम ब्रह्मानुभूतिः।
साक्षात्कारः सम्पादनीयः पुनः अत्र विधिर्नास्ति तत् साधने एव विधिः एवञ्च ब्रह्मज्ञानसाक्षात्कारार्थत्वेन ब्रह्मज्ञानं कथं सम्पादनीयम् इत्युक्ते तमेव धीरो विज्ञाय इति विज्ञानं तत्र विधीयते विज्ञानं नाम प्रयत्नपूर्वकं श्रवणं मननं निदिध्यासनम् इत्यादिकम् एवञ्च अत्रापि सूचनारूपेण श्रवणमनन निध्यासनानां विधानं वर्तते सोन्वेष्टव्यः स विजिज्ञासितव्यः अत्रापि श्रवणादीनां विधानम् अवगम्यते एवञ्च एवमादिषु श्रवणेषु संशयः भवति किं सकृत् प्रत्ययः कर्तव्यः आहोस्विद् आवृत्या इति प्रत्ययः ज्ञानं सकृत् कर्तव्यो वा ज्ञानं नाम अत्र श्रवणादिकं सकृत् कर्तव्यं वा अथवा आवृत्या पुनः पुनः पौनःपुन्येन कर्तव्यं वा किं तावत् प्राप्तं तत्र पूर्वपक्षिणः एवं वदन्ति सकृत् प्रत्ययः स्यात् प्रयाजादिवत् इति कुतः तत्र कारणमपि उच्यते तावता शास्त्रस्य कृतार्थत्वात् इति वेदवाक्येषु कथम् अस्माभिः अर्थयोजना कर्तव्या यावत् श्रूयते तावत् ततः अर्थः स्वीकार्यः शब्दम् अतिक्रम्य अर्थः स्वीकर्तुं न शक्यते यथा इदानीं ज्योतिष्टोमेन स्वर्गकामो यजेत इति वर्तते वाक्यं मम स्वर्गः अपेक्षते चेत् ज्योतिष्टोमयागः कर्तव्यः इदानीं यागः पौनःपुन्येन कर्तव्यो वा यागः एकवारं यागः कर्तव्यो वा इति अस्माभिः तत्र संशयः क्रियते वा संशयः एव न भवति तत्र कुतः आवृत्तेः तत्र अपेक्षैव नास्ति अवकाशः एव नास्ति एकवारं यागः यदि क्रियते सम्पूर्णः यागः एकवारं सम्पाद्यते चेत् स्वर्गः अवश्यं भविष्यति खलु एवमेव आत्मावारे द्रष्टव्य श्रोतव्यो मन्तव्यो निदिध्यासितव्य इत्यत्रापि श्रवणादीनाम् एकवारमेव तत्र विधानात् यथा स्वर्गार्थं यागः कर्तव्यः इति विधिः तथा अत्रापि श्रवणादिकं कर्तव्यम् इति विधिः एवञ्च श्रवणादीनाम् एकवारमेव अनुष्ठानं कर्तव्यं न तु पौनःपुन्येन तावतैव शास्त्रस्य अर्थवत्वात् तत्र एकः नियमः वर्तते सकृत् कृते शास्त्रमर्थवत् इति सकृत् कृते शास्त्रमर्थवत् शास्त्रं नाम वाक्यं वेदवाक्यं वेदवाक्यस्य अर्थवत्वं कदा सम्पाद्यते पूर्तिः कदा भवति इत्युक्तौ तदुक्तस्य अर्थस्य एकवारम् अनुष्ठानमात्रेण अर्थवत्वम् आगमिष्यति इदानीं वेदेन उक्तः यागः सः यागः एकवारं क्रियते चेदेव अलम् तेन अर्थः स्वर्गः भविष्यति एवमेव वेदोक्तानां श्रवणादीनामपि एकवारम् अनुष्ठानमात्रेण अर्थवत्वं सम्पाद्यते सकृत् कृते शास्त्रमर्थवत् इति न्यायेन एवञ्च श्रवणादीनां सकृदेव अनुष्ठानं न तु पौनःपुन्येन इति तत्र पूर्वपक्षस्य अभिप्रायः अवगम्यते खलु तत्र नावगम्यते चेत् पृच्छतु मध्ये सन्देहादिकं किमपि भवति चेत् तत्र क्लेशः कोऽपि नास्ति अस्तु आचार्य एवञ्च अत एव उक्तम् अश्रूयमाणायां हि आवृत्तौ क्रियमाणायाम् अशास्त्रार्थः कृतो भवेत् इदानीं तत्र आवृत्त्या कार्यम् इति कुत्रापि न श्रूयते यागे वा श्रवणादिषु वा एवञ्च अश्रुतस्य अश्रुतायाः आवृत्तेः यदि ग्रहणं तर्हि अशास्त्रार्थः एव कृतः भवति अवैदिकत्वम् आगच्छति अतः पौनःपुन्येन नैव कर्तव्यम् इति एकवारं क्रियते चेत् फलं भविष्यति इत्येव न पौनःपुन्येन नैव कर्तव्यं तथा क्रियते चेत् अशास्त्रार्थः एव कृतः भवति इति पूर्वपक्षिणः वदन्ति ननु असकृदुपदेशाः श्रूयन्ते उदाहृताः श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्येवमादयः इति इदानीम् अत्र सूत्रं सिद्धान्तसूत्रम् एवमेव आगच्छति किमिति अत्र समाधानं सूत्रे यथाश्रुतार्थः कः वर्तते इत्युक्तौ आवृत्तिः असकृदुपदेशात् इति श्रवणादीनाम् आवृत्तिरेव कार्या कुतः असकृदुपदेशात् असकृत् नाम अनेकवारम् उपदेशात् अस्य यथाश्रुतार्थः कः इति किञ्चित् चिन्तनीयम्
आत्मविषयकश्रवणस्य एकवारम्, आत्मविषयकमननस्य द्वितीयवारम्, आत्मविषयकनिदिध्यासनस्य तृतीयवारं श्रवणं वर्तते। एवञ्च आत्मविषयकज्ञानस्य त्रिवारं उपदेशः अत्र वर्तते। श्रवणम् एकवारमेव उक्तं, किन्तु श्रवणं समाप्य मननं कर्तव्यमिति आत्मविषयकमेव मननं तत्र विहितं। पुनः आत्मविषयकस्यैव निदिध्यासनस्य विधानं वर्तते। एवञ्च आत्मविषयकज्ञानस्य पौनःपुन्येन उपदेशात्, असकृत् उपदेशात् आवृत्तिरेव अत्र अभिप्रेयते इति यथाश्रुतः सूत्रार्थः। किन्तु अत्र साक्षात् नाम आवृत्तौ इदानीम् अस्माभिः आवृत्तिः अपेक्षते। आवृत्तौ इयं हेतुः दृढा न भवति। अत्र अस्य उपरपि सन्देहाः आगच्छन्ति। अतः उत्सूत्रव्याख्यानार्थं शङ्कराचार्यैः पूर्वमेव एवं तत्र उक्तं, नाम सिद्धान्तसूत्रे यः अर्थः उपलभ्यते तस्य उपरि शङ्कां पूर्वमेव कृत्वा समाधानम् अनन्तरं वदन्ति। भवतु, अत्र शङ्का एवमस्ति, एवमपि यावत् शब्दम् आवर्तयेत् सकृच्छ्रवणं सकृन्मननं सकृन्निदिध्यासनं चेति न अतिरिक्तम्। भवतु, आत्मविषयकज्ञानानाम् अनेकवारम् उपदेशः इत्युक्तं, किन्तु तत्र अन्ततः गत्वा किञ्चित् एवं चिन्तयतु, आत्मविषयकश्रवणस्य कतिवारम् उपदेशः? एकवारं। मननस्य एकवारं, निदिध्यासनस्य एकवारं। नाम अस्मिन् वाक्ये आत्मावारे द्रष्टव्यो श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्यत्र एकैकवारं श्रवणादीनां विधानम् उपदेशः वर्तते। अत्र आवृत्तिद्योतकं वाक्यं किमपि नास्ति। एकवारं श्रवणम्, एकवारं मननम्, एकवारं निदिध्यासनं क्रियते चेत् अयं वाक्यः अर्थवान् भविष्यति। तत्र पौनःपुन्यस्य अवकाश एव नास्ति। नाम वाक्यात् आवृत्तेः लाभः नैव अत्र वर्तते इति पूर्वपक्षिणाम् आशयः। अवगतं खलु? पौनःपुन्येन तत्र विषयस्य आत्मनः पौनःपुन्यं श्रूयते, न तु आत्मविषयकश्रवणादीनां पौनःपुन्यम्। एकवारं श्रवणम्, एकवारं मननम्, एकवारं निदिध्यासनं, तथैव अनुष्ठानं भवतु एकैकवारम् एकैकस्य साधनस्य, न तु पौनःपुन्येन इति तत्र पूर्वपक्षः। सकृदुपदेशेषु तु वेद उपासीत इत्येवमादिषु अनावृत्तिरिति। किञ्च क्वचित् ब्रह्मवेद ब्रह्मैव भवति, ब्रह्मवेद इति वेदशब्देन ब्रह्मज्ञानस्य उपदेशः। अपरत्र ब्रह्मेत्युपासीत इति उपासनाशब्देन ब्रह्मज्ञानस्य उपदेशः इति एकैकवारमेव धातुभेदेन तत्र उपदेशः श्रूयते। नाम ब्रह्मवेद इति यद् ब्रह्मज्ञानमुक्तं तस्यैव उपासीत इति पुनः धात्वन्तरेण कथनम् इति वक्तुं न शक्यते, धातुभेदेन अर्थभेदात् इति पूर्वपक्षिणाम् आशयः। एवञ्च आवृत्तिः अत्र नैव कर्तव्या इति अन्ततो गत्वा पूर्वपक्षिणाम् आशयः। तत्र एवं सिद्धान्तः उच्यते। एवं प्राप्ते ब्रूमः प्रत्ययावृत्तिः कर्तव्या। कुतः? असकृदुपदेशात्। श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्येवं जातीयको हि उपदेशः प्रत्ययावृत्तिं सूचयति। आत्मावारे द्रष्टव्यः, श्रोतव्यः, मन्तव्यः, निदिध्यासितव्यः इति आत्मविषयकज्ञानादीनां बहुवारम् उपदेशः एव प्रत्ययावृत्तिं सूचयति। पूर्वमुक्तं खलु, यथाश्रुतार्थः अयमेव। किन्तु इतः इतोपि किञ्चित् उत्सूत्रं व्याख्यानम् अवश्यम् अत्र अपेक्षते। अतएव पुनः सन्देहं करोति पूर्वपक्षी, ननु उक्तं यावत् शब्दम् आवर्तयेन्नाधिकम्। यावत् शब्दमेव, शब्देन यावदुच्यते तावदेव अत्र कर्तव्यम्। एकवारं श्रवणम्, एकवारं मननम्, एकवारं निदिध्यासनं भवतु खलु इति चेत् तत्र उच्यते न दर्शनपर्यवसानत्वात् एतेषाम्। अत्र किञ्चिदेव वदामि, तदनन्तरं पठामः, तदा सम्यक् अवगम्यते। अत्र आशयः कः? कुतः आवृत्तिः कर्तव्या इति सिद्धान्तिनः वदन्ति। आवृत्तौ उपयोगः कः इति किञ्चित् चिन्तयामः।
भगवद्गीतायामपि श्रूयते खलु तत्र अष्टमे अध्याये वा कुत्रचित् उपासनादिकं स्मरणादिकम् आमरणं कर्तव्यम् इति अग्रे अपि आगमिष्यति सूत्रम् आप्रायणात् तत्रापि हि दृष्टमिति भवतु। श्रुतोऽपि श्रूयते आसुप्तेरामृतेः कालं नयेद् वेदान्तचिन्तया इति। वाक्यान्तरेषु श्रूयते आवृत्तिः आसुप्तेः आमृतेः कालं नयेत् वेदान्तचिन्तया। वेदान्तचिन्तनं नाम वेदान्तश्रवणादिकम् एतत्त्रयं किमपि। एवञ्च वाक्यान्तरेषु श्रूयते तदाच्छाद्य अत्र विधिवाक्ये विचारः क्रियते। केवलं विधिवाक्यमादाय अत्र विचारः क्रियते। यतः विधौ विधिवाक्ये यदि आवृत्तिः श्रूयते तदा आवृत्तिसहित साधन विधानं श्रवणादि साधन विधानम् इति अर्थः अस्माकं लभ्यते। अतः अत्रैव प्रयासः क्रियते भवतु। एवञ्च अस्माभिः इदम् आलोचनीयं यत्र साधनानां फलम् अदृष्टरूपं भवति अदृष्टद्वारकं भवति तदा सकृत्कृते शास्त्रमर्थवत् इति न्यायः प्रवर्तते। यदा तु विहितसाधनानां फलं दृष्टरूपम् अदृष्ट अद्वारकं भविष्यति तदा तु तत्र सकृत्कृते शास्त्रमर्थवत् इति न्यायः न प्रवर्तते। किञ्चित् उदाहरणद्वारा पश्यामः। इदानीं तत्र किञ्चित् वर्तते व्रीहीन् प्रोक्षति इति मन्त्रः श्रुतः खलु। व्रीहीणां प्रोक्षणं तत्र विहितम्। व्रीहिप्रोक्षणं कतिवारं कर्तव्यम् इत्युक्तौ कतिवारं किमपि नास्ति। एकवारं जलं स्वीकृत्य तथा प्रोक्षणं क्रियते चेत् अलम्, एकवारं क्रियते चेत् अलं पौनःपुण्येन तत्र प्रोक्षणस्य अपेक्षा नास्ति। कुतः? तत्र दृष्टं प्रयोजनं किमपि नास्ति। प्रोक्षणे कृते व्रीहिषु संस्काररूपम् अदृष्टं किञ्चित् जायते। तादृशसंस्कारविशिष्टैः व्रीहिभिः पुरोडाशरूपं द्रव्यं कृत्वा हविः सम्पाद्य यदि यागः क्रियते तदा अस्माकं फलं भविष्यति। यदि प्रोक्षणरूपसंस्कारः तत्र न भवति तदा तत्कृतेन होमेन फलं न भविष्यति। अतः व्रीहीन् प्रोक्षति इति मन्त्रोक्तं प्रोक्षणं एकवारं क्रियते चेत् अलम्। एकवारं क्रियते चेत् तत्र संस्कारः आगमिष्यति। संस्कारविशिष्टैः तैः कर्तुं शक्यते। यतः संस्कारः कदा भवति इति अस्माभिः ज्ञातुं न शक्यते। तत्र वेदेन कतिवारं कर्तव्यम् इत्यपि नोक्तम्। अतः एकवारं क्रियते चेत् तत्र अलम्, तत्र चिन्ता नास्ति। किन्तु यत्र फलं दृष्टमस्ति नाम दृष्टरूपम् अदृष्टद्वारकं नास्ति, दृश्यमानं वर्तते फलं, तदा फलोत्पत्तिपर्यन्तम् अस्माकं साधनावृत्तिः अस्माभिः कर्तव्या। यथा तत्रैव व्रीहीन् अवहन्ति इति विधिर्वर्तते। व्रीहीन् प्रोक्षति इत्यनन्तरमेव व्रीहीन् अवहन्ति। पुरोडाशः कर्तव्यश्चेत् प्रथमतः अवहननं कर्तव्यम्। अवहननं कियत्पर्यन्तं कर्तव्यं? प्रोक्षणम् एकवारं कृतं खलु, तद्वदेव व्रीहीन् अवहन्ति इति एकवारम् अवहननं क्रियते चेत् सम्भविष्यति वा इत्युक्तौ नास्ति। यावत्पर्यन्तं तुषविमोकः न भविष्यति तावत्पर्यन्तम् अवहननस्य आवृत्तिः कर्तव्या एव। तदा एव तुषवियुक्तैः ओदनविशेषैः अस्माभिः पुरोडाशादिकं सम्पादयितुं शक्यते। तत्र धान्यैः अन्नरूपैः भवतु। एवञ्च व्रीहीन् प्रोक्षति इति विहितं। तत्र वाक्येषु वैलक्षण्यं किमपि नास्ति। पश्यताम्, व्रीहीन् प्रोक्षति इति प्रोक्षणम् एकवारमेव उक्तं, व्रीहीन् अवहन्ति इति अवहननमपि एकवारमेव उक्तं। किन्तु अवहननं दृष्टफलकं नाम दृष्टं तस्य फलं वर्तते तुषविमोकः इति। अतः तुषविमोकः यावत्पर्यन्तं न भविष्यति तावत्पर्यन्तम् अवहननं कर्तव्यमेव। एवञ्च अत्र व्रीहीन् प्रोक्षति इत्यत्र अदृष्टं फलं संस्कारः। अतः तत्र एकवारं क्रियते चेत् शास्त्रार्थः कृतो भवति। एवञ्च प्रकृते पश्यामः, आत्मावारे द्रष्टव्यः इत्यादिकं वर्तते खलु। अत्र फलं किं विवक्षितम्? आत्मदर्शनं फलं विवक्षितम्। आत्मदर्शनोद्देशेनैव श्रवणादिकम् अत्र विहितं। सम्यक्। एवञ्च दर्शनं नाम दृष्टं फलम्। अस्माकं ज्ञायते खलु इदानीम् आत्मा दृष्टः इति। आत्मानुभवः यावत्पर्यन्तं न भविष्यति तावत्पर्यन्तं
श्रवणमनननिदिध्यासनानाम् आवृत्तिः अवश्यं कार्या। यदा तु आत्मज्ञानोदयः भविष्यति, आत्मानुभवः अन्तः आगच्छति, तदा श्रवणादीनां समाप्तिः कर्तुं शक्यते। भवतु अतः अवहननवत् अत्र आवृत्तिरेव कार्या इति अस्माकं मूलसिद्धान्तः। तदेव अत्र पश्यामः। दृष्टान्तत्वेन तदेव उच्यते, न दर्शनपर्यवसानत्वात् येषां नाम श्रवणादीनां दर्शनपर्यवसानत्वात्, दर्शनरूप दृष्टफल अवसानत्वात् इति। दर्शनपर्यवसानानि हि श्रवणादीनि आवर्त्यमानानि दृष्टार्थानि भवन्ति। नाम दृष्टार्थत्वादेव श्रवणादीनि आवर्त्यमानानि। यथा अवघातादीनि तण्डुलादिनिष्पत्तिपर्यवसानानि तद्वत् अवहननादीनि तण्डुलनिष्पत्तिपर्यवसानानि आवर्त्यमानानि यथा भवन्ति तद्वदेव। अपि च उपासनं निदिध्यासनं च इत्येतत् अंतर्नीत आवृत्तिगुणैव क्रिया अभिधीयते। भवतु अत्र एकः विशेषः अंशः वर्तते। अवहन्नेपि इदं सम्यक् अस्ति। इदानीम् अवहननं नाम किं? तत्र पाषाणविशेषमादाय एवमेवं पुनः पुनः कर्तव्यं खलु। अवहननम् इति शब्दे एव पौनःपुण्येन ताडनम् इति उच्यते। पाषाणविशेषेण एवमेवं ताडनं पौनःपुण्येन कर्तव्यम् इति तत्र अवहनन शब्दे एव वर्तते सः अर्थः खलु। एवं निदिध्यासन शब्देपि आवृत्तिः इति अर्थः अंतर्नीतः, अंतर्नीत आवृत्तिगुणः एव निदिध्यासन शब्दः इति। निदिध्यासनं नाम किं? ध्यानं। ध्यानम् इत्यस्यैव विशेषरूपं किञ्चित्। भवतु ध्यानं नाम कः? एकवारं देवं स्मृत्वा यदि त्यजामः तद् ध्यानं भविष्यति वा? न भवति, स्मरणं केवलं भविष्यति। यथा पाठारम्भे अस्माभिः स्मरणं क्रियते, केवलं स्मरणमात्रम्, एकवारं स्मर्यते अस्माभिः। पौनःपुण्येन यदि क्रियते तदा एव तस्य ध्यानम् इति नाम क्रियते खलु। लोकेपि सः व्यवहारः वर्तते। एवञ्च निदिध्यासनम् इति शब्दे एव पौनःपुण्येन कर्तव्यम् इत्यर्थः अवगम्यते। तत् साहचर्यात् श्रवणे मनने च तदनुसन्धेयम्। एवञ्च मननेपि तत् श्रूयते। श्रवणं नाम कदाचित् एकवारं स्यात्। यथा विद्यालये केचन महान्तः आगच्छन्ति, ते किञ्चित् भाषणं कुर्वन्ति, तत् श्रूयताम् इत्युक्तौ तेन यदुच्यते तत् श्रुत्वा त्यक्तव्यम्। एकवारं क्रियते चेत् अलम्। किन्तु वेदान्तश्रवणम् इत्यत्र तथा नास्ति। कुतः? इतरसाहचर्यात्। मननं नाम पौनःपुण्येन आलोचनं। यावत् संशयनिवृत्तिः तावत् पौनःपुण्येन आलोचनं। निदिध्यासनं पौनःपुण्येन चिन्तनम्। एतत् साहचर्यात् श्रवणमपि पौनःपुण्येन श्रवणं, विचारः, गुरुमुखतः विचारः पौनःपुण्येन इति। एतत् त्रयमपि पौनःपुण्येन कर्तव्यरूपमेव अत्र विधीयते। न तु सकृत् कृते अत्र शास्त्रम् अर्थवत् भवति इति। भवतु अपि च उपासनं निदिध्यासनं च अंतर्नीत आवृत्तिगुणैव क्रिया अभिधीयते। तथा हि लोके गुरुमुपास्ते राजानमुपास्ते इति च यः तात्पर्येण गुरुवादीन् अनुवर्तते स एवम् उच्यते खलु। लोके राजानमुपास्ते अयं गुरुमुपास्ते इत्युक्तौ एकवारं गत्वा सल्यूट् कृत्वा गम्यते चेत् अयं गुरुमुपास्ते इति नास्ति। आगत्य नमस्कारं कृत्वा गतवान् इत्येव उच्यते। गुरुमुपास्ते इति कदा वदन्ति? नैरन्तर्येण गुरुम् अनुवर्तयन् तत्रैव यदि तिष्ठति, सर्वदा गुरुसेवां यदा करोति तदा एव गुरुमुपास्ते राजानमुपास्ते इति उपासनाशब्दप्रयोगः क्रियते खलु। एवं तत्तुल्यमेव अत्र ध्यानशब्दः। ब्रह्मेत्युपास्ते इति वा भवतु, ध्यानं वा भवतु, मननं वा भवतु, श्रवणं वा भवतु, इदं सर्वमपि अंतर्नीत आवृत्तिगुणकमेव इति अत्र अभिप्रायः भवतु। तथा ध्यायति प्रोषितनाथापतिम् इति या निरन्तर स्मरणा पतिं प्रति सा उत्कण्ठा सैवमभिधीयते। भवतु या प्रोषितनाथ, प्रोषित इत्युक्तौ
वासः प्रवासे यः भवति सः प्रोषितः इत्युच्यते। कदाचित् मृतः इत्यपि वक्तुं शक्यते। भार्यां गृहे त्यक्त्वा भर्ता कदाचित् प्रवासं गच्छति, तदा भार्या किं करोति? सदा तद्ध्यानपरा भवति, पतिध्यानपरा भवति। एवं या उत्कण्ठा पतिं प्रत्येव नैरन्तर्येण आलोचनां करोति सा किमुच्यते? ध्यायति। प्रोषितनाथा भार्या पतिं ध्यायति इत्युच्यते। ध्यानशब्दप्रयोगः तत्रैव क्रियते यत्र पौनः पुण्येन अस्माभिः चिन्त्यते इति भवतु। अत्र ध्यानशब्दस्य पौनःपुण्यार्थकत्वम् उक्तम्, उपासनाशब्दस्य उक्तम्, ज्ञानशब्दस्य तु पौनःपुण्यार्थकत्वं नास्ति खलु। तर्हि निदिध्यासनं नाम निदिध्यासितव्यः इत्यत्र पौनःपुण्येन विधानं भवतु, श्रोतव्यः इत्यत्र पौनःपुण्येन विधानं मास्तु इति कदाचित् संशयः स्यात्। साहचर्यादिति अस्माभिः चिन्तितं, तदपेक्षया इतोपि उत्कृष्टः हेतुः अत्र उच्यते। वदामि, विद्युपास्त्योः वेदान्तेषु अव्यतिरेकेण प्रयोगो दृश्यते। इदानीं विदधातुः वेत्ति, विदधातोः एवं उपासनार्थकधातोश्च अव्यतिरेकेण एकस्मिन्नेव अर्थे प्रयोगाः अत्र दृश्यन्ते वेदान्तेषु। कुत्र पश्यामः? यस्तद्वेद यत्सवेद समयै तदुक्तः इति रैक्वविद्यायाम् इदम् आगच्छति। कदाचित् श्रुतं स्यात् रैक्वः इति कश्चन श्रेष्ठः भविष्यति। हंसाः आगत्य जानश्रुतिं राजानं प्रेरयन्ति। तत्र केवलं कर्ममात्रं क्रियते चेत् नालं, किन्तु ज्ञानार्जनमपि कर्तव्यम्। अतः परोक्षरूपेण ऋषयः हंसरूपेण आगत्य राजानं तत्र प्रेरयन्ति। सा कथा महती वर्तते, अतः इदानीं सद्यः मास्तु। तत्र इदमस्ति, यस्तद्वेद यत्सवेद समयै तदुक्तः। तत् तत्त्वं यः वेद, यः रैक्वः वेद, यत्स वेद, यश्च पुनः तादृशमेव अन्यः कश्चन वेत्ति। नाम रैक्वः ज्ञातवान् तादृशं तत्त्वम्, अन्योऽपि कश्चन तं तत्त्वं यदि जानाति तर्हि सः महान् भवति इति तत्र वक्तव्यं भवतु। अत्र ज्ञातव्यं किमस्ति? अत्र वेदशब्देन उपक्रमः वर्तते। उपासनमेव, अत्र ब्रह्मोपासनं किञ्चित् उच्यते। इदञ्च ब्रह्मोपासनं विदधातुना उपक्रान्तम् उपासनम्। अनन्तरं किमस्ति? अनुम एतां भगवो देवतां शाधियां देवताम् उपास्ये इति। अत्र उपासनाशब्देन उपसंहारः वर्तते। अत्र एवमेव स्वीकरोतु, तत्र चर्चां कथाम् अनन्तरं पश्यामः कदाचित्। अत्र विदधातुना उपक्रमः, उपास्तिधातुना उपसंहारः। एवञ्च उपक्रमोपसंहारेषु यदि धातुभेदेन अर्थभेदः स्वीक्रियते तर्हि वाक्यभेदः आगच्छति। उपक्रमः अन्यस्य विषयस्य, उपसंहारः अन्यस्य विषयस्य इत्युक्तौ तत्र प्रकरणमेकं नागच्छति। अतः तत्र किं कर्तव्यम्? उभयत्रापि धात्वर्थः एक एव इति वक्तव्यम्। एवञ्च विदधातुना उपक्रम्य उपास्तिधातुना तत्र उपसंहारात् उभयत्र धात्वर्थः एक एव इति ज्ञातव्यः। अनन्तरं क्वचिच्च उपासनया उपक्रम्य विधिना उपसंहरति। यथा मनोब्रह्मेत्युपासीत भाति च तपति च कीर्त्या यशसा ब्रह्मवर्चसेन एवं वेद। पूर्वं किमुक्तं? विदधातुना उपक्रम्य उपास्तिधातुना उपसंहारः। अत्र मनोब्रह्मेत्युपासीत इति उपास्तिधातुना उपक्रमः। अनन्तरं भाति च तपति च कीर्त्या यशसा ब्रह्मवर्चसेन एवं वेद इति विदधातुना उपसंहारः। अत्रापि एकमेव प्रकरणम्, उभयत्र धात्वर्थः एक एव इति वक्तव्यम्, अन्यथा क्लेशः उक्तरीत्या आगच्छति। अनेन किं ज्ञायते? प्रकृतसन्दर्भे कः उपयोगः अस्य इत्युक्तौ विदधातोः उपास्तिधातोश्च
अर्थ अर्थभेदो नास्ति इति वेदान्तानां निर्णयः अत्र दृश्यते। एवञ्च ध्यानं वा भवतु श्रवणं वा भवतु सर्वम् अन्तर्नीत आवृत्तिगुणकमेव इति। नाम अत्र ग्राह्यः विषयः कः वर्तते इत्युक्तौ यथा उपास्ति धातुः अन्तर्नीतगुणकः वर्तते एवं विधिधातुरपि अन्तर्नीत आवृत्तिगुणक एव इति अयम् अंशः अनेन विचारेण ग्राह्यः। प्रकृते स एव योजनीयः वर्तते। यथा निदिध्यासितव्यः इत्यत्र आवृत्तिविशिष्टमेव निदिध्यासनं विधीयते, एवं श्रवणमपि आवृत्तिविशिष्टमेव विधीयते। आवृत्तिविशिष्टमेव गुरुमुखतः विचाररूपं श्रवणं विधीयते, एवं मननमपि आवृत्तिविशिष्टमेव विधीयते इति अनेन विचारेण ज्ञातव्यः। तस्मात् असकृदुपदेशेषु सकृदुपदेशेष्वपि आवृत्तिसिद्धिः। असकृदुपदेशस्तु आवृत्तेः सूचकः भवतु। एवञ्च अनेन अन्ततः किमुक्तं, यत्र वेदा उपासीता इति उपासनादीनां विधानं तत्र उपदेशः वर्तते इत्येतावन्मात्रेण उपासनं एकवारं क्रियते चेदलम् इति न चिन्तनीयं। तत्र अन्तर्नीत आवृत्तिगुणकः वर्तते इति ज्ञातव्यम्। असकृदुपदेशाः यत्र श्रूयन्ते तत्र तु संशयः एव नास्ति, तत्र अवश्यं पौनःपुन्येनैव विचारादिकं कर्तव्यम् इति एतावत्पर्यन्तं प्रथमसूत्रस्य अर्थः। अस्य अत्र सन्देहाः सन्ति चेत् पृच्छन्तु, अन्यथा अग्रे गच्छामः सूत्रान्तरे। अवगतं वा अत्र सन्देहाः सन्ति वा केऽपि? नास्ति आचार्य। तर्हि अग्रे गम्यते। अग्रिमं सूत्रं सम्पाद्य लिङ्गाच्च। एवञ्च हेत्वन्तरमपि अत्र उच्यते। आवृत्तौ नाम श्रवणादीनाम् आवृत्तिः कर्तव्या इत्यत्र हेत्वन्तरमपि लिङ्गाच्च। लिङ्गमपि प्रत्ययावृत्तिं प्रत्याययति। तथा उद्गीतविज्ञानं प्रस्तुत्य आदित्य उद्गीतः इत्येतत् एकपुत्रतादोषेण अपोद्य रश्मीं स्वं पर्यावर्तयात् इति रश्मिबहुत्वविज्ञानं बहुपुत्रतायै विदधत् सिद्धवत् प्रत्ययावृत्तिं दर्शयति। तस्मात् सामान्यात् सर्वप्रत्ययेष्वावृत्तिसिद्धिः। भवतु। अत्र किमस्ति, उद्गीतविद्या वर्तते, उद्गीतप्रकरणं छान्दोग्ये वर्तते। तत्र अस्माभिः ग्राह्यः अंशः यः वर्तते तं वदामि प्रसङ्गात्। एवञ्च कश्चन अन्यं प्रति वदति, आदित्योपासनं कुरु, उद्गीतोपासनं करोतु, उद्गीतोपासनेन च पुत्रलाभः भविष्यति इति उक्त्वा च तत्र एवमपि वदति, उद्गीतः नाम सामवेदे कश्चन भागः भवति। साम इति एकः मन्त्रः इति चिन्तयतु। गानविशेषः एकः मन्त्रः इत्युच्यते। तत्र मन्त्रविशेषे वाक्यानि बहूनि भवन्ति। तत्र आदिमः भागः, वाक्यभागः यः भवति तस्य उद्गीतः इति नाम। तस्य उद्गीतस्य आदित्योपासना कर्तव्या। नाम उद्गीते आदित्यं दृष्ट्वा उपासना। यथा सालग्रामे विष्णुबुद्ध्या उपासना क्रियते, एवं साम्नि अपि नाम सामभागम् उच्चार्य तस्मिन् उद्गीते, अथवा उच्चार्य इत्युक्तौ ध्यात्वा वा उच्चार्य वा तत्र तस्मिन् उद्गीते आदित्यदृष्टिः कर्तव्या इति आदित्योपासनं तत्र विधीयते। तेन पुत्रलाभः भविष्यति। भवतु अत्र अयं कश्चन वदति, उद्गीतविज्ञानं प्रस्तुत्य आदित्य उद्गीतः इत्येतत् एकपुत्रतादोषेण अपोद्य। यदि केवलम् एकस्य नाम एकत्वविशिष्टस्य आदित्यबिम्बस्य उद्गीते दृष्टिं सम्पाद्य यदि उपासना क्रियते तर्हि किं भवति?
एकः एव पुत्रः मम तथैव जातं नाम सः वदति कश्चन तत्र कथायां छान्दोग्ये यदि एकत्वविशिष्टमादित्यम् उद्गीते उपासते तर्हि किं भवति एकः एव पुत्रः तत्र भविष्यति फलत्वेन यदि रश्मीनां नाम अनेकत्वविशिष्टानां सूर्यरश्मीनाम् उद्गीते उपासना क्रियते तर्हि बहुपुत्रलाभः भविष्यति अतः त्वं रश्मीन् पर्यावर्तय इति उक्तवान् अत्र अस्माभिः ग्राह्यः अंशः कः वर्तते इत्युक्तौ रश्मीन् पर्यावर्तय इति पदं वर्तते पर्यावर्तय इत्यस्य पुनः पुनः नाम पौनःपुण्येन ध्यानं कुरु इति सिद्धवत् तत्र उपदेशः वर्तते नाम ध्यानं नाम एकवारम् इति बुद्धौ न त्यक्त्वा पर्यावर्तय इति सिद्धवदेव उपदेशः रश्मीनेव पौनःपुण्येन आवर्तय इति ध्यानार्थे तत्र पौनःपुण्यम् उक्तम् एतदनुसारेण सर्वत्रापि उपासनादिषु पौनःपुण्यं सिद्ध्यति तत् साधारण सगुणब्रह्मोपासनं वा भवतु निर्गुणब्रह्मोपासनं नाम निर्गुणब्रह्मज्ञानार्थं यत् साधन विधानं वर्तते तद्विषये वा भवतु सर्वत्रापि पौनःपुण्येनैव तत्र साधनाभ्यासः कर्तव्यः न तु एकवारम् इति ज्ञायते लिङ्गाच्च लिङ्गं नाम अत्र सामर्थ्यं हेतुः इत्यादिकं किमपि उच्यते अर्थवादोन्नीता युक्तिः काचन अर्थवादः कथा भवति खलु कथायां दृष्टा काचन युक्तिः तस्य लिङ्गम् इति नाम एवञ्च लिङ्गाच्चापि अत्र ज्ञायते आवृत्त्यैव इदं कर्तव्यम् इति भवतु अत्र कश्चन महान् विचारः वर्तते भवतु 10 निमेषपर्यन्तं किञ्चित् पश्यामः पूर्वपक्षं किञ्चित् भवतु अत्र भवतु नाम साध्यफलेषु प्रत्ययावृत्तिः तेषु आवृत्तिसाध्यस्य अतिशयस्य सम्भवात् यस्तु परब्रह्मविषयः प्रत्ययः नित्यशुद्धबुद्ध मुक्तस्वभावम् आत्मभूतं परं ब्रह्म समर्पयति तत्र किमर्था आवृत्तिः इति भवतु अयं प्रश्नः अत्र उदेति आवृत्तेः प्रयोजनं किम् इति अत्र वक्तव्यम् इदानीं कदाचित् भवद्भिः कण्ठस्थं क्रियते खलु कस्यचित् गद्यभागस्य वा पद्यभागस्य वा यदा कण्ठस्थीकरणं भवति तदा पौनःपुण्येन आवृत्तिरूपेण क्रियते कुतः एकदा पाठमात्रेण अस्माकं बुद्धौ न तिष्ठति एकः अंशः तिष्ठति पुनः आवृत्य अपरः अंशः अपि आगत्य तिष्ठति इति एकैकवारं यदि आवृत्तिः क्रियते तदा एकैकः अंशः नूतनः आगत्य बुद्धौ तिष्ठति इति आवृत्तेः तत्र प्रयोजनं दृष्टम् अन्यत्र कुत्रापि आवृत्तेः प्रयोजनं दृश्यते कस्यचित् नूतनस्य अंशस्य आगमनम् इति किन्तु ब्रह्मज्ञानविषये आवृत्तेः प्रयोजनं नैव दृश्यते कुतः अंशानाम् अभावात् इदानीं ब्रह्म कीदृशं नित्यबुद्धमुक्तस्वभावम् एकरूपम् इति वर्तते एकरूपं निर्विशेषं ज्ञानस्वरूपं ब्रह्म एतादृशे ब्रह्मणि आवृत्त्या यदि उपासना क्रियते तर्हि कः लाभः एकवारं श्रवणेन यन्नागच्छति तत् अनेकवारं क्रियते चेत् आगच्छति इत्यत्र किं तत्र आगच्छति किं नागच्छति सः विशेषः वक्तव्यः किन्तु सः विशेषः ब्रह्मणि नास्ति यः निर्विशेषं ब्रह्म अवगतम् एवञ्च तदेव पृच्छ्यते साध्यफलेषु प्रत्ययावृत्तिः किञ्चित् फलं साध्यते चेत् नूतनं तर्हि प्रत्ययावृत्तिर्भवतु तेषु आवृत्तिसाध्यस्य अतिशयस्य सम्भवात् यस्तु परब्रह्मविषयः प्रत्ययः नित्यशुद्धबुद्धमुक्तस्वभावमेव आत्मभूतं परं ब्रह्म समर्पयति ज्ञानं यज्ञानं तत्र किमर्था आवृत्तिः तत्र किं फलमस्ति आवृत्तिसाध्यं किमस्ति सकृच्छ्रुतौ च ब्रह्मात्मत्व प्रत्ययानुपपत्तेः आवृत्त्यभ्युपगमः
इति चेत् न भवतु। अत्र अत्र एवं चलति संवादवत्। पूर्वपक्षी किञ्चित् वदति, पुनः एकदेशी सिद्धान्ते एकदेशी आगत्य पुनः किञ्चित् वदति, पुनः तस्य खण्डनं पूर्वपक्षी करोति इति इदानीं पूर्वपक्षग्रन्थः चलति किञ्चित् कालम्। इदानीं मध्ये अयम् आगत्य वदति, इदानीम् अस्ति अत्र आवर्तिसाध्यः कश्चन अंशः। इदानीम् अयम् आत्मा, अहं जीवः, परमात्मा च अन्यत्र कुत्रचित् वर्तते। सर्वेषां खलु तथैव ज्ञानं वर्तते, अहमन्यः परमात्मा अन्यः सः अन्यत्र कुत्रचित् वर्तते इति। इदानीम् अनयोः एकत्वज्ञानम् अपेक्षितम्। अयं जीवात्मैव परमात्मा इति आत्मनि ब्रह्मात्मता बुद्धिः अपेक्षते। ब्रह्मात्मता बुद्धिः सकृच्छ्रुते न भवति। एकवारं श्रवणमात्रेण ब्रह्मात्मता प्रतिपत्तिर्न भविष्यति, अतः अत्र आवृत्तेरुपयोगः इति चेत् इति एकदेशी वदति। पूर्वपक्षी तं खण्डयति, न आवृत्तावपि तदनुपपत्तेः। यदि एकवारं नावगम्यते तर्हि बहुवारम् उक्तं चेदपि तथैव भवति। इदानीं कञ्चन इदानीं नास्तिकः कश्चन भवति इति चिन्तयतु, अथवा आत्मैक्यं जीवब्रह्मैक्यं यः नाङ्गीकरोति तम् आनीय पुरस्तात् स्थापयित्वा वदतु आत्मैव ब्रह्म इति वदतु। शृणोति वा? सः नैव शृणोति। शतवारं वदामश्चेदपि सः न शृणोति। एकवारं श्रवणमात्रेण यदि नावगम्यते तर्हि बहुवारं श्रवणेपि सैव गतिः, तत्र उपयोगः कोऽपि न भविष्यति। आवृत्तावपि तदनुपपत्तेः। यदि हि तत्त्वमसि इत्येवं जातीयकं वाक्यं सकृत् श्रूयमाणं ब्रह्मात्मत्वप्रतिपत्तिं नोत्पादयेत्, ततः तदेव आवर्त्यमानम् उत्पादयिष्यति इत्यत्र का प्रत्याशा स्यात्? एकवारं नोत्पादयति चेत् तत्त्वमसि इति वाक्यं पौनः पुण्येन उत्पादयिष्यति इत्यत्र आशा का वर्तते? इदानीम् अन्येपि वेदाध्ययनं कृतवन्तः ये जीवब्रह्मैक्यं नेच्छन्ति, तेपि अध्ययनम् उपनिषदाम् अध्ययनं कृतवन्तः, किन्तु तेषां ब्रह्मात्मतावगमः न जातः। तत्त्वमसि इति श्रुत्या ब्रह्मात्मतावगमः न जातः। एकवारं न ज्ञायते चेत् बहुवारं क्रियमाणे अवगम्यते इत्यत्र आशा का वर्तते? अथोच्येत। पुनः एकदेशी आगत्य वदति, न केवलं वाक्यं कञ्चिदर्थं साक्षात् कर्तुं शक्नोति, अतः युक्त्यपेक्षं वाक्यम् अनुभावयिष्यति ब्रह्मात्मत्वम्। भवतु, केवलं वाक्यमात्रेण अनुभवः नागच्छति, वाक्यस्य युक्त्यपेक्षा वर्तते। एवञ्च तत्त्वमसि इति वाक्यस्य युक्तिसाहाय्यं यदा उपलभ्यते तदा युक्तिसहितमिदं वाक्यं ब्रह्मात्मतानुभवं जनयिष्यति इति चेत् पुनः तत्र वदति पूर्वपक्षी, तथापि आवृत्त्यानर्थक्यमेव। अस्मिन्नपि पक्षे आवृत्तेः अनर्थक्यमेव। सापि हि युक्तिः सकृत्प्रवृत्तैव स्वार्थम् अनुभावयिष्यति। इदानीम् एकवारं श्रवणं कृतं, पुनः एकवारं युक्त्यनुसन्धानं कृतं, तावन्मात्रेण ब्रह्मात्मतानुभवः स्यात्। यदि एकवारं प्रवृत्तापि युक्तिः ब्रह्मात्मतानुभवं न जनयिष्यति तर्हि पौनःपुण्येन क्रियमाणेपि जनयिष्यति इत्यत्र आशा कापि नास्ति, पूर्वोक्तरीत्यैव। अथापि स्यात् युक्त्या वाक्येन च सामान्यविषयमेव विज्ञानं क्रियते, न तु विशेषविषयम्। यथा अस्ति मे हृदये शूलम् इत्यतः वाक्यात् गायकम्पादिलिङ्गाच्च शूलसद्भावसामान्यमेव परः प्रतिपद्यते, न विशेषम् अनुभवति, यथा स एव शूली। विशेषानुभवश्च अविद्यायाः निवर्तकः, तदर्था आवृत्तिः इति चेत् न। भवतु, अत्र पुनः एकदेशी आगत्य वदति। इदानीं कश्चन आगत्य वदति, अस्ति मे हृदये शूलम्। शूलम् इत्युक्तौ पेन्, हार्ट् अटैक् वत् आगच्छति खलु, तद् बहु वेदना आगच्छति। इदानीं मम हृदये बहु वेदना आगच्छति, अस्ति मे हृदये शूलम् इति कश्चन परः वदति चेत् अन्यः तं दृष्ट्वा
कीदृशीं वेदनाम् अनुभवति इति ज्ञातुं प्रभवति वा? इदानीं रमेशः इति कश्चन वर्तते। रमेशः उक्तवान् मम हृदये वेदना अस्ति इति। हृदये वेदना अस्ति इति वाक्यात् अर्थावबोधः भवति। तस्य गात्रकम्पादिनापि वेदनां ज्ञातुं प्रभवति, किन्तु परोक्षरूपेणैव अनुभवस्तु नागमिष्यति अन्यस्य सुरेशस्य। रमेशः एव तदीयां वेदनां सम्यक् ज्ञातुं प्रभवति, अनुभवः तस्यैव भवति खलु। एवञ्च तत्त्वमसि इति वाक्यात् युक्त्या च साक्षादेव अनुभवः नागच्छति, पौनःपुण्येन सः अनुभवः आगच्छति। यदा तु ब्रह्मानुभवः आगच्छति तदा सः अनुभवः अविद्यां निवर्तयिष्यति इति एकदेशिना उक्तम्। इदं बुद्धौ स्थापयतु। इदानीम् एकदेशिना सह संवादः पूर्वपक्षिणां नाम अनयोः परस्परं संवादः अत्र मध्ये एवं चलति। तत्र पुनः पूर्वपक्षी वदति न असकृदपि तावन्मात्रे क्रियमाणे विशेषविज्ञानोत्पत्त्यसम्भवात् न हि सकृत्प्रयुक्ताभ्यां शास्त्रयुक्तिभ्याम् अनवगतः विशेषः शतकृत्वोऽपि प्रयुज्यमानः अभ्यवगन्तुं शक्यते खलु। इदानीं रमेशे या वेदना वर्तते तां वेदनां सुरेशः शतधा शृणोति चेदपि, शतधा युक्त्या अनुसन्धानं करोति चेदपि अवगन्तुम् अनुभवितुं न शक्नोति। साक्षात् अनुभवः तस्य नागच्छति खलु। अन्यस्य वेदना अन्यस्य अनुभवे नागच्छति। शास्त्रयुक्तिभ्यां शतवारं आवृत्ताभ्यामपि शतवारम् आवृत्तिः क्रियते चेदपि अनुभवः न आगच्छति। एवमेव यदि तत्त्वमसि इति वाक्यात् ब्रह्मात्मतावबोधः एकवारं नागच्छति, नाम एकवारं श्रवणेन एकवारं युक्त्यनुसन्धानेन यदि अनुभवः नागमिष्यति तर्हि शतवारं आवृत्तिः क्रियते चेदपि सः अनुभवः नैव आगमिष्यति इति। उभयत्र समानमस्ति, प्रयुज्यमानः अभ्यवगन्तुं शक्यते। तस्मात् यदि शास्त्रयुक्तिभ्यां विशेषः प्रतिपद्यते, यदि वा सामान्यमेव उभयथापि सकृत् प्रवृत्ते एव ते स्वकार्यं कुरुतः इत्यावृत्त्यनुपयोगः भवतु। विशेषज्ञानं सामान्यज्ञानम् इत्युक्तं खलु। शास्त्रयुक्तिभ्यां यदि सामान्यज्ञानं भवति प्रथमवारं तर्हि तदेव तिष्ठति, शतवारम् अभ्यासेपि तदेव भवति, विशेषविज्ञानं नागच्छति। यदि विशेषविज्ञानम् आगच्छति प्रथमवारं तर्हि कार्यं सञ्जातम्, आवृत्तेः अपेक्षा नास्ति भवतु। फलं यत्किमपि भवतु, सामान्यज्ञानं वा विशेषज्ञानं वा, उभयथापि आवृत्तेः उपयोगो नास्ति। न च सकृत्प्रयुक्ते शास्त्रयुक्ति कस्यचिदपि अनुभवं नोत्पादयतः इति शक्यते नियन्तुं विचित्रप्रज्ञत्वात् प्रतिपत्ॄणां। किञ्च इदमपि उच्यते, एकवारश्रवणेन एकवारमननेन निदिध्यासनेन च ब्रह्मज्ञानं न भविष्यति, ब्रह्मानुभवः ब्रह्मसाक्षात्कारः नोत्पद्यते इति नियन्तुं नैव शक्यते। यतः कश्चन अतीव बुद्धिमान् भवति, सत्त्वगुणविशिष्टः, तस्य एकवारश्रवणमात्रेणापि ब्रह्मानुभवः स्यात् कदाचित्। अतः एवं नियन्तुं न शक्यते विचित्रप्रज्ञत्वात् प्रतिपत्ॄणां। प्रतिपत्तारः विचित्रप्रज्ञाः सन्ति। एकवारं न भवति, बहुवारं क्रियते चेदेव आगमिष्यति इति नियन्तुं तत्र न शक्यते। अपि च अनेकांशोपेते लौकिके पदार्थे सामान्यविशेषवती एक अनवधानेन एकैकम् अंशम् अवधारयति अपरेण अपरं स्यादपि अभ्यासोपयोगः, यथा दीर्घप्रपाठग्रहणादिषु न तु निर्विशेषे ब्रह्मणि सामान्यविशेषरहिते चैतन्यमात्रात्मके भवतु। इदानीम् अस्माभिः पूर्वमेव चिन्तितं खलु। इदानीं दीर्घप्रपाठकादिग्रहणेषु एकैक आवृत्त्या एकैकः अंशः गृह्यते।
एकः भागः बुद्धौ तिष्ठति एकया आवृत्त्या, द्वितीयावृत्त्या अपरः अंशः आगच्छति। इदानीं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् इति श्लोकं स्वीकरोतु। प्रथमावृत्त्या शुक्लाम्बरधरम् इति अंशः बुद्धौ तिष्ठति। द्वितीयावृत्त्या द्वितीयः भागः, आवृत्त्यन्तरेण अन्यः भागः इति बहुवारं आवृत्त्या तत्र किं भवति, सर्वांशेऽपि श्लोकः बुद्धौ तिष्ठति, कण्ठस्थं भवति। एवञ्च अनेकांशोपेते तत् सम्भवति, किन्तु निर्विशेषे चैतन्यमात्रात्मके सामान्यविशेषरहिते चैतन्यमात्रात्मके प्रमोत्पत्तौ अभ्यासापेक्षा नैव युक्ता। पुनः पुनः अभ्यासेन तत्र अयं विशेषः आगच्छति, अयं विशेषः अपगच्छति इत्यत्र किमपि नास्ति, प्रयोजनं किमपि न दृश्यते। अतः आवृत्तिः नैव अपेक्षते, आवृत्तेः अनपेक्षा एव इति एतावत्पर्यन्तं पूर्वपक्षः सञ्जातः, पूर्वपक्षविचारः। नाम आवृत्तेः प्रयोजनं नोपलभ्यते, अतः आवृत्तिर्मास्तु, सकृदेव श्रवणादीनाम् अनुष्ठानं न तु पौनः पुण्येन इति। तत्र इतोपि समाधानं लघ्वेव वर्तते, किन्तु किञ्चिदिव विचारः इत्यादिकम् अग्रे आगमिष्यति। श्वः पश्यामः, अत्र समयः अधिकः नास्ति, 5 निमेषाः वर्तते, अतः किञ्चिदिव समाधानं उक्त्वा अत्र स्थापयामः। किमपि नास्ति, अत्र आवृत्तेः किं फलम् इत्युक्तौ इदानीं पौनःपुण्यं आवृत्त्या श्रवणं यदि क्रियते तर्हि शब्दनिष्ठसंशयादिनिवृत्तिर्भवति। परोक्षसत्तानिश्चयः इत्युच्यते खलु, श्रवणस्य फलं परोक्षसत्तानिश्चयः, नाम परोक्षतया ब्रह्मसत्तानिश्चयः श्रवणेन भवति। सत्तानिश्चयः कदा भवति? संशयनिवृत्तौ। संशयनिवृत्तिः कदा भवति? अभ्यासेन भवति। एकवारं पठनेन कदापि सम्पूर्णावगमः न भवति। कुतः? सन्देहाः बहवः सन्ति इति कृत्वा। यद्यपि ब्रह्म निर्विशेषं, तत्र आवृत्तिसाध्याः अंशाः न सन्ति ब्रह्मणि, किन्तु आवृत्ति निवर्तनीयाः अंशाः सन्ति, सन्देहरूपाः, तदेव अविद्यारूपाः इति भाष्ये उच्यन्ते। एवञ्च आवृत्त्या अस्माभिः किं क्रियते? सन्देहनिवृत्तिः। एवं मनने निदिध्यासने च, निदिध्यासने तु सन्देहनिवृत्तिर्नास्ति, श्रवणे मनने च सन्देहनिवृत्तिः असम्भावनानिवृत्तिः इति इत्येतदेव। इतरनिवृत्त्यर्थमेव आवृत्त्यपेक्षा। निदिध्यासने तु विपरीतभावनानिवृत्तिः, केवलम् एकाग्रतया आत्मन्येव बुद्धेः संस्थापनार्थं तत्र अभ्यासः। श्रवणे मनने च सन्देहादिनिवृत्त्यर्थं, निदिध्यासने च बुद्धेः एकाग्रता सिद्ध्यर्थं। सम्यक्। एवञ्च आवृत्तेः अत्र उपयोगः अवश्यं भवति। तत् श्वः भाष्यकारमुखतः पङ्क्तिमुखतः श्वः पश्यामः। अद्य एवम् उक्त्वा समापयिष्यामि। सन्देहाः केऽपि सन्ति चेत् पृच्छन्तु। भवतु। तर्हि अत्र स्थापयामः। पुनः श्वः 3 नमो नमः। नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।